कृष्ण कन्हैया की जय। भागवत भगवान की जय। सनातन धर्म की कल्याणेश्वर महादेव की जय। गोपाल मात की जय। गुरु महाराज की जय। सनातन धर्म की जय। गंगा मैया की जय। गौ मैया की जय। हरि ओम नमः पार्वती पतये हर हर महादेव। पावनधरा कुंद्रोड़ी धामમાં આજે જોત જોતામાં પતિત પાવની માં ગંગાનો 7મો દિવસ, મોક્ષનો દિવસ। ધન્ય છે આ ભૂમિ જ્યાં શ્રીમદ ભાગવતની કથા જ્ઞાન ગંગા વહી રહી છે। કૃષ્ણના સાનિધ્યમાં કૃષ્ણ કથા પતિત પાવની વહેતી વહેતી આજે 7મા દિવસે આપણને સ્નાન અને પાન કરાવી રહ્યું છે। જન્માંતરે ભવિત પુણ્ય પ્રદાન ભાગવતમ લભેત। અનેક પુણ્યના પ્રભાવથી આપણને ભાગવત પ્રાપ્ત થાય છે। વ્યાસજી મહારાજને પ્રાર્થના કરી। વ્યાસજી મહારાજ આ પતિત પાવનીમાં મને સ્નાન કરાવો, પાન કરાવો એવા ભાવ સાથે વ્યાસજી મહારાજને નમસ્કાર કરી શ્રવણ કરવા માટે આપણે બેઠા છીએ। તો નમસ્કાર કરીએ વ્યાસજી મહારાજ। भगवते वासुदेवाय स्वस्ति श्री गणेशाय नमः। श्री श्री गुरुभ्यो वंशे कैमरे में है ना, कैमरे में तो डालना है। अडानी जाने ये ढीलो है। मांगो ना हाल दो। हाँ चल भाई। मांगो ना हेलमेट डाल है ना। कृष्ण पंकज पंजरांदे अधीर प्राण समय कंठावरोदन स्मरण
द्वारिकाधीश की जय। श्री बालकृष्ण लाल की जय। श्री राधा माधव की जय। श्री उमाय मात की जय। श्री हिंगलाज मात की जय। श्री कल्याणेश्वर महादेव की जय। ओम नमः पार्वती पतये हर हर
सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। वासनाद् वासुदेवस्य वासितं भवनात्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते। नमोऽस्तुते व्यासविशालबुद्धे फुलारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमय प्रदीपः यं प्रवचन्तमनुपेतमपेतकृत्यं वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतया तरोभिनेन्दो स्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करा प्रभुदेवैः सदा वन्दिता सा पातु सरस्वती भगवती निशेषजाड्यापः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरो गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। योऽन्तः प्रवेश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्याश्च हस्तचरणश्रवणत्वभागिन् प्राणं नमो भगवते पुरुषाय तुभ्यम्। प्रभो नन्दकुमार मे स्वामिनी वृषभानुजा कृतार्थोऽहं कृतार्थोऽहं न संशय। हे गोविन्द हे गोपाल हे गोविन्द हे गोपाल हे दयानिधान हे दयानिधान। द्वारिकाधीश की जय। आओ ભગવાનના ચરણમાં મન ચિત્તને સમર્પિત કરી હૃદયની આસન લગાડી ભગવાનની પૂજા કરી ભાવ દામોદર સ્તોત્રથી ભગવાનનું અર્ચન કરી करारविन्देन पदारविन्दं
कृष्णाय वयं नमः। वासनाद् वासुदेवस्य वासितं भवनात्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते। नमोऽस्तुते व्यासविशालबुद्धे फुलारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमय प्रदीपः यं प्रवचन्तमनुपेतमपेतकृत्यं वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतया करवोऽभिनेन्दो स्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करा प्रभुदेवेश वन्दिता सा मां पातु सरस्वती भगवती निशेषजाड्यापः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरो गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। योऽन्तः प्रवेश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्याश्च हस्तचरणश्रवणत्वभागिन् प्राणं नमो भगवते पुरुषाय तुभ्यम्। प्रभो नन्दकुमार मे स्वामिनी वृषभानुजा कृतार्थोऽहं कृतार्थोऽहं न संशय। हे गोविन्द हे गोपाल हे गोविन्द हे गोपाल हे दयानिधान हे दयानिधान। द्वारिकाधीश की जय। आओ ભગવાનના ચરણમાં મન ચિત્તને સમર્પિત કરી હૃદયને આસન લગાડી ભગવાનની પૂજા કરી ભાવથી દામોદર સ્તોત્રથી ભગવાનનું અર્ચન કરી करारविन्देन पदारविन्दं मुखारविन्दे विनवेशयं तं वटस्य मात्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि।
શ્રી હરિનારાયણ લક્ષ્મીનારાયણના ચરણમાં વંદન કરી રાધા રમણના ચરણમાં વંદન કરી મામોમાય હિંગલાજના ચરણોમાં વંદન કરી કલ્યાણેશ્વર મહાદેવના ચરણોમાં વંદન કરી આવેલા સમગ્ર ભૂદેવોના ચરણોમાં વંદન કરી તથા સમસ્ત શ્રોતાજનોના હૃદયમાં બિરાજમાન પરમ તત્વને વંદન કરી પિતૃમોક્ષાર્થે શ્રીમદ ભાગવત મહાપુરાણ જે ભગવાનનું વાંગમય સ્વરૂપ છે એને વંદન કરતા કરતા, એને ભજતા ભજતા, એને યજન કરતા કરતા, એનું સ્મરણ કરતા કરતા 7મા દિવસની કથા કાલિગેલી વાણીમાં પ્રારંભ કરીએ છીએ. આવો ભગવાન સાથે પ્રીત લગાડીએ. સાંસારિક લૌકિક સુખ સામગ્રી જે છે એને છોડી ભગવાન પ્રત્યેની પ્રીતિ આપણી દ્રઢ બને. આવો ભગવાનના ચરણોમાં આપણે રતિ થાય, ભગવાનને સાથે આપણી પ્રીતિ થાય, ભગવાનનું કથા શ્રવણ મનન અને ચિંતન કરીએ. મનુષ્યનું અંતિમ લક્ષ્ય છે. હમણાં તો આપણે માયામાં ફસાયેલા છીએ એટલે આપણે ખબર નથી કે અંતિમ લક્ષ્ય શું છે આપણું. પણ સત્ય એ છે કે માણસનું અંતિમ લક્ષ્ય ભગવાનમાં અથવા ભગવાનના ચરણોમાં રતિ થાય, પ્રેમ થાય. એ અંતિમ લક્ષ્ય છે જીવનું. કોઈ વ્યક્તિ આપણને કોઈ વસ્તુ લેવા માટે મોકલે કોઈ દુકાને, દુકાનવાળાને આપણે સમજાવી જે વસ્તુ હું લેવા માટે આવ્યો છું એ વસ્તુ તું મને આપ. દુકાનવાળો આનાકાની કરે છે ને. ઓમ સમાનાય સ્વાહા. ભગવાનને વંદન કરી પાણીની ચમચી પકડો, ભગવાનને બતાવી કરી અને થાળીની અંદર છોડી દેવાનું છે. મધ્ય જલમ સમર્પયામિ. ફરીથી ભગવાનને ભોગ લગાડો. ઓમ પ્રાણાય સ્વાહા, ઓમ અપાનાય સ્વાહા, ઓમ વ્યાનાય સ્વાહા, ઓમ ઉદાનાય સ્વાહા, ઓમ સમાનાય સ્વાહા. પાણીની ચાર આચમની ભગવાનને બતાવી કરી થાળીની અંદર છોડીએ. ઉત્તરાપોષ્ણમ સમર્પયામિ. હસ્ત પ્રક્ષાલ 4 વખત છોડવાનું છે. ઉત્તરાપોષ્ણમ સમર્પયામિ. મુખ પ્રક્ષાલનમ સમર્પયામિ. મુખી આચમને જલમ સમર્પયામિ. કરોત વર્તનાથે પ્રાતઃ નમસ્કારમ. હાથ જોડીને નમસ્કાર કરી લ્યો. નમસ્કારમ નમસ્કારોમિ. ભગવાનને મુખવાસ અર્પણ કરશો. પાણીની ચમચી પકડી રાખો. તાંબૂલમ ભોગે ફલમ મહદેવ્યમ નાગવલ્લી દલેર્યુતમ એલાદેચોર્ણ સંયુક્તમ તાંબૂલમ પ્રતિગ્રહ્યતા. ભૂર્ભુવઃ તાંબૂલમ સમર્પયામિ. ચાલો હવે ભગવાન આગળ કિરણ દક્ષિણા, સોનાની દક્ષિણા અર્પણ કરશું. પાણીની ચમચી પકડી રાખો. પછી જ્યારે વંદન કરવો ઉભા થાવ એટલે ત્યાં કંઈક મૂલ્ય ધરી દેજો ભગવાનને. પૂરગૌરમ કરુણાવતારમ સંસાર સારમ ભુજગેન્દ્રહારમ સદા વસંતમ હૃદયારવિંદે
मंगलम भवानी शरणं नमामि मंगलम भगवान विष्णु मंगलम गरुडध्वज मंगलम पुरुषार्थ मंगलाय तनोहरि सर्वमंगल मंगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते नारायणी नमोस्तुते। लक्ष्मी नारायण भगवान की जय। નીચે બેસી જાઓ, ખાલી જગ્યા જોઈ કરી અને આરતીની થાળી મૂકી દો। નવું એક ફૂલ લેવાનું, પુષ્પ લેવાનું, બાકી ઉપરથી ફેરવાનું અને ભગવાનના ચરણોમાં તમારા સન્મુખ સામે જે ભગવાન છે એના ચરણોમાં અર્પિત કરી દેવાનું છે। આરતી હાથમાં લેવાની છે, જમણા હાથથી ફૂલ ફેરવાનું છે। નમ દેવા આત્માભિવંદનમ વહ। પછી આરતી નીચે મૂકવાની, બે હાથેથી, બંને હાથેથી આરતી લેવાની છે। પાછળ તમારા ધર્મપત્નીઓ જે બેઠી છે એમને અર્પણ કરી દો, આપી દો, એ પણ આરતી લઈ લે। પરિવારના બીજા બધાએ પણ આરતી લઈ લેજો। દેવાય ઓમ નમો ભગવતે વાસુદેવાય ઓમ નમો ભગવતે વાસુદેવાય ઓમ નમો ભગવતે વાસુદેવાય ઓમ નમો ભગવતે વાસુદેવાય ઓમ નમો ભગવતે વાસુદેવાય। પાણીની ચમચી પકડી રાખો, પ્રિયતામ નમઃ છોડી દો। લક્ષ્મી નારાયણ ભગવાન કી જય। ચલો અગ્રે કર્મ છે લઈ લો, પુણ્યવાચનનું સ્મરણ કરાવી દઈ, બરાબર। પછી દિગ્દર્શન વગેરે બારે કરાવશો। ઓમ તત્વાજામિ બ્રહ્મણા વંદમાનસ્તદાશાસ્તે જજમાનો હવિર્ભિઃ અહેરમાનો વરુણેહ બુદ્ધિર્ષકો સમાન આયુઃ પ્રમોખીઃ મકરસ્થં પાશહસ્તં અંબશાં પતિમીશ્વરં આવાહે પ્રતીકીશં વરુણં યાદશાં પાશપાણે નમસ્તુભ્યં પદ્મીં જીવનાયકં પુણ્યાહ વાચनं યાવत् तावदवं सन्निधो भव पुण्यावादनस्थितकरुणाय नमो नमः। सकलोपचारार्थे गन्धाक्षरैः सम्पूज्य पुष्प आवो देवास इमहे पामं प्रयत्ध्वरे आवो देवास आशिको जज्ञासो अवामहे। ॐ देवाः आयान्तु यातु दहनापयान्तु विष्णोर्देवयजनं रक्ष भूमो प्रादेशं कुर्यात्। आ महाराज જેમ કરે ને એવી રીતે ક્રિયા કરો। પહેલી આંગળી અંગૂઠો જમીન પર વેદ કરો। ભગવાન પાસે આપણે યજ્ઞ કરવા માટે એક વેદ જેટલી ભૂમિ માંગીએ છે તેવો ભાવ છે। બાદ અમે જમણી બાજુ આવી જજો, આ બાજુ। ઓમ અન્નવગનીરુખસામગ્રમખ્યદન્વાહાનિ પ્રથમો જાત વેદાઃ અનુસૂર્જસ્ય પુત્રા ચ રશ્મિન્નનુદ્યાવા पृथिवी आततंथ आनि दमग्नि मग्नि कोणे निधाय हुम फट इति ओम ओम अग्नि नारायण देव की जय। सपुत्न्या उपमा अस्य विष्टाः शतश्च जोनिमा शतश्च विवाह यज्ञ ब्रह्मणे नमो नमः। सकलोपचारार्धगन्धाक्षतपुष्पैः सम्पूज्य तिलं समर्प्य पुनः पूजये। ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा। त्रणवकजडमुख्या पौत्राभूषणमस्तवृक्षालनमुखवृक्षालनं समर्पयामि। कोलोदवर्धनार्थे कोटि कोटि नमस्कारान् नमस्करोमि। जमणा हाथे पाणीनी चमची पकड़जो અને ઓમ સૂર્યાય સ્વાહા ઓમ સૂર્યાય સ્વાહા ઓમ દેવાસંતકો સોદમ મહાદેવ શિવરાય મહાદેવ જ્યેષ્ઠાય મહાદેવ જ્ઞાન રાજેન્દ્ર સંજીયાય ઓમ ગગૃમ શિવ શિવ કુમરાજ સોમસ્માગમ બ્રાહ્મણાના ગુરાજા ઓમ ચંદ્રમસે સ્વાહા ઓમ ચંદ્રમસે સ્વાહા ઓમ ચંદ્રમસે સ્વાહા ઓમ ચંદ્રમસે સ્વાહા ઓમ અગ્નિદૂતમ પુરોધ દેહવ્યવાહમ બપ્રુવે દેવા आसादयादिह। ओम भौमाय स्वाहा ओम भौमाय स्वाहा ओम भौमाय स्वाहा ओम भौमाय स्वाहा ओम उद्देश्य स्वागत विजय ग्रह निद्रा बुद्धे सब
सत्यद्वितरणविषयवादितमानश्च सीदतः ॐ बुधाय स्वाहा ॐ बुधाय स्वाहा ॐ बुधाय स्वाहा ॐ बुधाय स्वाहा ॐ बृहस्पतये अधियदर्जोरेह किमधिपादिकृतमज्जने भूतति तेजवसरसप्रजात तस्मात् सुत्रगणे हि चित्रम् ॐ बृहस्पतये स्वाहा ॐ बृहस्पतये स्वाहा ॐ बृहस्पतये स्वाहा ॐ बृहस्पतये स्वाहा ॐ अन्नात् परिश्रुतो रसं ब्रह्मण वैविपक्षत्रं वयः सोमं प्रजापतिहिरतेन सत्यमिन्द्रियं पिपानको शुक्रं दश इन्द्रस्येन्द्रियमिदं वयोमृतं मधु ॐ शुक्राय स्वाहा ॐ शुक्राय स्वाहा ॐ शुक्राय स्वाहा ॐ शुक्राय स्वाहा ॐ शन्नो देवीरभिष्टयापो भवन्तु वेदे संजोरभिस्रवन्तु नः ॐ शनैश्चराय स्वाहा ॐ शनैश्चराय स्वाहा ॐ शनैश्चराय स्वाहा ॐ शनैश्चराय स्वाहा ॐ कयानश्चित्रा भवतु ते सदा वृतसखा कया सचिष्टया वृता ॐ राहवे स्वाहा ॐ राहवे स्वाहा ॐ राहवे स्वाहा ॐ राहवे स्वाहा ॐ ईश्वराय स्वाहा ॐ उमायै स्वाहा ॐ उमायै स्वाहा ॐ स्कन्दाय स्वाहा ॐ स्कन्दाय स्वाहा ॐ यमाय स्वाहा ॐ कालाय स्वाहा ॐ कालाय स्वाहा ॐ चित्रगुप्ताय स्वाहा ॐ चित्रगुप्ताय स्वाहा ॐ अग्नये स्वाहा स्वाहा ॐ पृथिव्यै स्वाहा ॐ पृथिव्यै स्वाहा ॐ नारायणाय स्वाहा ॐ नारायणाय स्वाहा ॐ इन्द्राय तिरोहते स्वाहा ॐ एतावानस्य महिमातो ध्यायांश्च गोरुघः पादोऽस्य वृषभाभूतानि त्रिपादस्यामृतं दिवि स्वाहा ॐ त्रिपादूर्ध्वोदयपुरीराधोश्चेहा भवत् पुनः ततोऽभ्यकं व्यक्रामशासनानसने अभि स्वाहा ॐ ततो विराडजायत विराजो अधिगोरुघः सजातो अत्यर्जतपश्चात् भूमिमधो पुरः स्वाहा ॐ तस्माद्दिनः सर्वभूतः सम्प्रेतं प्रगदाज्यं पशुष्टांश्चक्रे वायव्यानारण्याग्राम्याश्च ये स्वाहा ॐ तस्माद्जगनाद्बहुतरजः सामानि जग्निरे छन्दाक्षुषिजग्निरे तस्माद्यजुस्तस्मादजायत स्वाहा ॐ तस्मात् स्वा अजायन्त जे केचोभयादतः गावो हविग्निरे तस्माज्जाता अजावयः स्वाहा ॐ दञ्जन्नम्बरे वृक्षन् गुरुभञ्जातमग्रतः तेन देवा अयजन्त सद्य जगश्च जे स्वाहा ॐ यत्पुरुखं व्यददुः गदिदाप्य कल्पयन्न मुखं किमस्यासीत् किं बाहु किमूरुपाद उच्येते स्वाहा ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तस्य च वैश्यः पदव्यात्मशूद्रो अजायत स्वाहा ॐ चन्द्रमा मनसो जात चक्षोः सूर्यो अजायत स्तोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत स्वाहा ॐ स्वाहा ॐ यत्पुरुषेण हविका देव जग्नमतन्वत मिको सर्वतस्तकवाद्यतिष्ठदशाङ्गुलम् स्वाहा ॐ पुरुष एले लभ्यो सर्वञ्जभूतं यच्च वाक्यम् उताम्रत तत्वशेषानो जदन्नेनातिरोहते स्वाहा ॐ एतावानस्य महिमातो ज्यायांश्च गोरुखः पादस्य वृषभाभूतारत्रिपादस्यामृतं दिवे स्वाहा ॐ ततो विराडजायत विराजो अधिपूर्वण्याग्राम्याश्च ते स्वाहा ॐ तस्माद्यग्नात्तद्बहुतरजः सामानि जग्निरे छन्दाक्षुषिजग्निरे तस्माद्यजुस्तस्मादजायत स्वाहा ॐ तस्मादश्वा अजायन्त देवेयो भयातः रागो भजग्निरे तस्माज्जाता अजावयः स्वाहा स्वाहा ॐ ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य वैश्यः पदव्यात्मशूद्रो अजायत स्वाहा ॐ चन्द्रमा मनसो जातश्चक्षुस्तोत्राद्वायुश्च प्राणश्च मुखादग्निर्जायत स्वाहा ॐ नाभ्यः आदिरन्तरिक्षको शिष्टोऽन्त्योः समवर्तत पद्भ्यां भूमध्यस्था स्तोत्रा तथा लोकं कल्पेन स्वाहा ॐ पूर्वकेण अधिकादेव जग्नमतन्वतः वसन्तोष्याशीतजलैर्मयिमः सरजले स्वाहा ॐ सप्तास्यासनपेतः श्रीसप्तशमितः कृतः देवाजग्नन्तन्वानपग्नपुरुकं पशुं स्वाहा ॐ जग्नेन जग्नमेदन्त देवास्तानि कर्माणि कथमान्याशमेनागम्यमानसदन्त पूर्वे सात्यासन्ति देवाः स्वाहा ॐ सहस्रशीलिका गुरुभः सहस्राक्षरसहस्रपादः भूमिको सर्वस्वेत्वाद्यतिष्ठदशाङ्गुलं दिवे स्वाहा ॐ त्रिपादूर्ध्व उदयपुरुकः पादस्येह भवत्पुनः ततोऽभ्यक्तं विक्रामचासनानशने विश्वाहा ॐ ततो विराटजायत विराजो अधिगोरकः सजातो अत्यदिच्यतपश्चात् ब्रह्मदो पुरः स्वाहा
ओम तस्मात् विघ्नात् तद्बहुतः सर्वभूतः संभ्रष्टते स्वाहा ओम तस्मात् विघ्नात् तद्बहुतः प्रेचः सामान्य जग्निरे छन्दात् कुशजग्निरे तस्मात् यजुस्तस्मादजायत स्वाहा ओम तस्मात् श्वा अजायन्त जेगे जोगयादतः गावो जग्निरे तस्मात् जाता अजावयः स्वाहा ओम तञ्जत्नम्बरे वृक्षं पुरुगञ्जातमग्रगः तेन देवा अयजन्त सद्या रेखष्टजे स्वाहा ओम जत्पुरुगं ददतु कदिदभ्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपाद उच्यते स्वाहा ओम ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य दिदवेश्यः कृताकुशूद्रो अजायत स्वाहा ओम चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्रद्वायुश्च प्राणश्च मुखादग्निरजायत स्वाहा ओम सप्तास्यासन् परिधयस्त्रिः रक्तसमितः कृताः देवा जत्यग्नन्दन्वाना अदग्नं पुरुषं वशुं स्वाहा ओम जत्नेन जत्नमयजन्त देवास्तानि धर्माणि कृतवन्यासन्नो देहनाकं राक्षससर्वादसभूमिगो सर्वत्रस्वरिद्वाततिष्ठदशाङ्गुलं स्वाहा ओम मुरुग एवेदकुं सर्वञ्जत भूतञ्च भाव्यमौतामृतत्वशेषानो ददनेनातिरोहति स्वाहा सर्वतः ऋचः सामान्य जग्निरे छन्दाकुश जग्निरे तस्माद्यजुष्टस्मादजायत स्वाहा ओम तस्मात् अजायन्त जेके चोभयादतः गावोः जग्निरे तस्मात् जात अजावयः स्वाहा ओम तञ्जग्नम्बरे प्रोक्षन् पुरुकिञ्जातमग्रतः तेन देव अयजन्त ओम ब्राह्मणस्तु मुमासद्बाहुराजन्यकृतः ऊरुदर्शयविष्यविभाकुशूद्रो अजायत स्वाहा ओम चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत स्तोत्राद्वायुश्च प्राणश्च मुखादग्निर्जायत स्वाहा तिष्ठदशाङ्गुलं स्वाहा ओम बुरुख एवेदकं सर्वञ्जतभूतञ्च भाव्यं मौतामृतत्वशेषानो जदन्नेन तिरोहति स्वाहा ओम एतावानस्य महिमातो ज्यायांश्च पूरुकः पादस्य वृषभा भूतानि त्रिपादस्य मृतन्दिरि स्वाहा ओम त्रिपादूर्ध्व उदितपुरुकः पादस्येह भवत्पुनः संश्चक्रे वायुज्ञानारण्याग्रहण्याश्चदे स्वाहा ओम तस्मात् विघ्नात् तद्बहुतः सामान्यजित्निरे छन्दात् कुलिजित्निरे तस्मात् यजुस्तस्मादजायत स्वाहा ओम तस्मादश्वा अजायन्त देकेजो भयादतः गावो हजग्निरे तस्मात् जाता अजावयः स्वाहा कदिदाभ्यकल्पयन्न मुखं किमस्यासीत् किं बाहो किमूरोपादा उच्यते स्वाहा ओम ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जलवैश्यः प्रजाकुशूद्रो अजायत स्वाहा ओम चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत स्वाहा विष्णोद्योः समवर्तत प्रजां भूमिर्दिशः श्रोत्रास्तथा लोकान् प्रकल्पयन् स्वाहा ओम जत्पुरुषेण हविका देवा जत्तमतन्वता वसन्तोऽस्यासीदाज्यङ्ग्रिक्मैद्मः शरत्कविः स्वाहा ओम सप्तास्यासन् परिधयस्त्रिः सप्तसमितः कृताः देवा जत्यग्नन्दन्वाना अबद्धन् पुरुखं वशं स्वाहा ओम जत्नेन चित्तमयजन्त देवास्तानि धर्माणि प्रथमन्यादन्नो देहनाकं महिमानः सचन्द्रचित्रपुष्पे सद्याः सन्ति देवाः स्वाहा ओम ओम सहस्रशीरेखा पुरुष सहस्राक्ष सहस्रपाद सभूमिगो सर्वतः स्फुरितवादतशतशाङ्गुलं स्वाहा ओम पुरुष एवेदकं सर्वञ्जत भूतञ्च भाव्यं उतामृतत्वशेषानो जदन्नेनातिरोहति स्वाहा ओम एतावानश महिमादो जायांश्च पुरुष पादोश्च विश्वभूतानि त्रिपादशामृतं दिवि स्वाहा ओम त्रिपादूर्ध्व उदैत पुरुष पादोश्चेह भवत पुनः ओम ततो विराजयत विराजो अधिपुरुषः सजातो अतरिचत पश्चात् भूमिमतो पुरः स्वाहा ओम तस्माद्यग्नात् सर्वतः संवृतं प्रकटाजम् अपशुष्टांशक्रे वायुव्यानारण्याग्राम्यष्टजे स्वाहा जग्निरे तस्माद्यजुष्टस्मादजायत स्वाहा ओम तस्मादश्वा अजायन्त जेके चोभयादतः गावोः जग्निरे तस्मात् जात अजावयः स्वाहा ओम तञ्जग्नम्बरे प्रोक्षन् पुरुषोद्योः समवर्तत प्रजां भूमिर्दिशः श्रोत्रास्तथा लोकान् प्रकल्पयन् स्वाहा ओम जत्पुरुषेण हविका देवा जत्तमतन्वता वसन्तोऽस्यासीदाज्यङ्ग्रिक्मैद्मः शरत्कविः स्वाहा ओम सप्तास्यासन् परिधयस्त्रिः सप्तसमितः कृताः देवा जत्यग्नन्दन्वाना अबद्धन् पुरुखं वशं स्वाहा ओम जत्नेन चित्तमयजन्त देवास्तानि धर्माणि प्रथमन्यादन्नो देहनाकं महिमानः सचन्द्रचित्रपुष्पे सद्याः सन्ति देवाः स्वाहा ओम ओम सहस्रशीरेखा पुरुष सहस्राक्ष सहस्रपाद सभूमिगो सर्वतः स्फुरितवादतशतशाङ्गुलं स्वाहा ओम पुरुष एवेदकं सर्वञ्जत भूतञ्च भाव्यं उतामृतत्वशेषानो जदन्नेनातिरोहति स्वाहा
ओम एतावान शमयमादो जायांष्टपूर्वक पादोश्च विश्वभूतानि त्रिपादशामृतं देवी स्वाहा ओम त्रिपादोर्ध्वपूर्वक पादोश्चेन भवतु पुनः स्वाहा स्वाहा ओम चंद्रामृतां स्वाहा ओम शुचिभाषामलंजशमलक्रिनाशनं भूतिमसमृद्धिं सर्वाणि स्वाहा ओम गड्ढद्वारं कृष्णांगरिष्णीश्वरेश्वरपूजां कामीयोपैश्रीं स्वाहा ओम मनसाकामातुं श्री स्वाहा ओम कर्दनेन प्रजापुरामि संभोगर्तम श्री स्वाहा स्वाहा ओम ओम अशोपूर्वामृतमध्यम श्रीनाथ प्रबोधिनं श्रियं देवकोय श्रीमादेवी सदां स्वाहा ओम कांसोस्मिताय न प्राकारं मदरं जलं तें तृप्तां दर्वयन्तीं पद्मश्रितां पद्मवर्णां तामयोगोय श्रियं स्वाहा ओम चन्द्रां प्रभासां यशसां जलं तें श्रियं लोके निष्पतिष्ठौ वृक्षुबिल्वतस्य फलां तपसानुद्युन्दमायन्तराय शिवालक्ष्मी स्वाहा ओम उपेतमां देवसकीर्तिष्ठमणिनासः प्रादुर्भूतो सुरासुरेस्मिन् कीर्तिमृत्युन्दहात्मे स्वाहा ओम क्षुप्तिवासमलं जसम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्मेग्वा ओम कर्दमेन प्रजाभूतामयि सम्भवकर्दनं श्रियं वासमे कुले मातरं पद्ममालिनीं स्वाहा ओम आपत्सर्जन्त सिद्धानि तिग्लतवस्मै गृहिणी च देवी मातरं श्रियं वासमे कुले स्वाहा ओम मातरं पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयं लक्ष्यं जातवेदो माव स्वाहा श्रीकामस्तततं जपे स्वाहा ओम हिरण्यवर्णामरणीं सुवर्णं दुर्जयं चन्द्रां हिरण्यं लक्ष्मीं जातवेदो माव स्वाहा ओम तामावर्जातवेदो लक्ष्मीं भगामि यस्यानिर्णयं कामशं पुरुषानः स्वाहा ओम अश्वपूर्वामृतमध्यमस्ते नादप्रभुदें श्रियं देवीं पोय श्रीमादेवी दुसुदां स्वाहा ओम कांसोस्मितानिर्णय प्राकारामार्त्रां जलं तें तप्तां परमेन्ने मध्यसिदां पद्मवर्णां योगोय श्रियं स्वाहा ओम चन्द्रां श्रियं लोके देवदुष्टापतनं तां पद्मिनीं शरणं अहं प्रपदे लक्ष्मीं निश्चितां ब्रह्मणे स्वाहा सकलकीर्तिशमनिनां जपरादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं मृत्युञ्जयदातु स्वाहा ओम क्षुद्रभाषामलंदिष्टमलक्ष्मीनासेनां विभूतिं समृद्धिं च सर्वाण्येकं स्वाहा ओम गन्धद्वारं पुष्टाङ्गरिष्णीश्वरेश्वरभूतरं दाम्योपैश्रीं स्वाहा धरां पुष्करनिष्ठं चन्द्रामणिं चन्द्रां देवीमाव स्वाहा मार्द्रां यौकर्निष्ठं सुमनं हेमांशं सूर्यां हिरण्यगतिजातवेदोमाव स्वाहा रणरजतसर्जं चन्द्रां हिरण्मयं लक्ष्मीं जातवेदोमाव स्वाहा ओम ताम आवजातवेदो लक्ष्मीं परमगामिनीं श्यामिरण्यमिन्द्यं गामशं पुरुषानं स्वाहा ओम अशोपूर्वामृतमध्यमस्तेनादप्रबोधिनं श्रियं देवोय श्रीमादेवी दुसुदां स्वाहा ओम कांसोस्मिताय न प्राकारं मदरं जलं तें तृप्तां तर्पयन्तीं पद्मश्रितां पद्मवर्णां तामयोगोय श्रियं स्वाहा ओम चन्द्रां प्रभासां यशसां जलं तें श्रियं लोके देवी विष्णुमुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीं नशकां तां ऋणे स्वाहा ओम उपेतमं देवसकीर्तिष्ठमणिनासः प्रादुर्भूतो सुरासुरेस्मिन् कीर्तिं मृत्युञ्जयात्मे स्वाहा ओम सृष्टिवासमलं जसम् अलक्ष्मीं नाशयाम्यहम् भूतिं समृद्धिं च सर्वाणि निर्मे गृहास्त्रां यष्करेण्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयं लक्ष्मीं जातवेदो माव स्वाहा ओम ताम आवजातवेदो लक्ष्मीं परमगामिनीं श्यामिरण्यं प्रभुतं गावदस्सु स्वामिनित्यं पुरुषानं स्वाहा ओम यशदेवरेतो भूत्वा जुहुयादजमनुभवं सुप्तं पञ्चदशर्जं च श्रीकामसततं जपे स्वाहा ओम हिरण्यवर्णामरणीं सुवर्णं पद्मवर्णां तामयोपैश्रीं स्वाहा ओम चन्द्राप्रभासां विशेषाजनं श्रियं लोके देवदुष्टामदरां तामपद्मिनीं शरणमहं प्रपद्ये लक्ष्मीं निश्चितां तं पुणे स्वाहा आदित्यवर्ण्यतपस्वती जातो वनस्पतिस्थौ वृक्षतुबिल्वतस्य फलानि प्रसन्नोदन्तमायन्तराय शुभाय लक्ष्मी स्वाहा वासुदेवाय स्वाहा ओम नमो भगवते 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 वासुदेवाय स्वाहा થઈ જાઓ તો તમારા જે પરિવારજનો હોય ઓમ ભગવતે વાસુદેવાય સ્વાહા ઓમ નમો ભગવતે વાસુદેવાય સ્વાહા ओम नमो भगवते वासुदेवाय स्वाहा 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 नमस्कार करी ऊभा थई जईशुं આગળ જઈને ઓમ કરવાનો હોય સ્વાહા ઓમ નમો ભગવતે વાસુદેવાય સ્વાહા ઓમ નમો ભગવતે વાસુદેવાય સ્વાહા
ओम नमो भगवते वासुदेवाय स्वाहा ओम नमो भगवते वासुदेवाय स्वाहा ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय स्वाहा ओम नमो भगवते वासुदेवाय स्वाहा ओम नमो भगवते वासुदेवाय स्वाहा चलो पगे लागी ऊपर થઈ જજો આગળ બીજા આવી જજો ફટાફટ स्वाहा ओम नमो भगवते वासुदेवाय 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 स्वाहा स्वाहा ओम नमो भगवते वासुदेवाय स्वाहा चलो पगे लागी ऊभा થઈ જઈશું આગળ બીજા જેને ઓમ કરવાનો હોય ફટાફટ આવી જજો આગળ स्वाहा ओम नमो भगवते वासुदेवाय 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 स्वाहा चलो ऊपर થઈ જજો ओम नमो भगवते वासुदेवाय स्वाहा वंदन करेंगे ओमाय स्वाहा ओम बुधाय स्वाहा ओम बृहस्पतये स्वाहा ओम शुक्राय स्वाहा ओम शनैश्चराय स्वाहा ओम राहवे स्वाहा ओम केतवे स्वाहा तथा जमनहदे पाणिनि चंद्री पकड़ो प्रारब्धस्य कर्मणः शांतता सिद्धिर्धर्म शरीरे आयु आरोग्य प्राप्ति पूर्वकम जड़ मुकी आपो બધા હાથની અંદર મુગટ થોડું થોડું હાથમાં લઈ લો ચલો શીઘ્રતા રાખજો થોડી सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा बुद्धिः सोमं विवपृत्रः शुभ्रविद्वान् जहि शत्रूरपमृधों दस्वाधा भयं अस्मिन् होमकर्मणि न्यूनातिरिक्त दोषपरिहारार्थम् अमुकसंख्याभिः आहुतिहवनं च अहं करिष्ये जडक्रियापो ओम अग्निवाय सूर्येभ्यः स्वाहा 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 जमनादि दादा पाणी जमती पकड़ो प्रारब्धस्य कर्मणः सांगता सिद्ध्यर्थं ब्रह्माग्नि समर्पितो गणेशमदः सूरुजोग्येन आवः सदुज्ञा उपमा तस्य विष्टाः शतश्चरो निमशतश्च दिवः अग्निन्दूतं पुरोददे हव्यवाहमुपप्रो લખો લખો યા ક્યાં કયા છે અને એ જે મહારાજ ની હતા ને કે એ ચાર રસ્તે તે રખે છો કોઈ પાછો વળી નેરે જો ના બરાબર અને બોલજે પણ नमो नमः पूर्णाहुति द्रव्य से तिलकादिकं करिष्ये ओम प्रारब्धस्य कर्मणः सांगता सिद्ध्यर्थं वसुष्ठारा समर्पितं पूर्णार्घोपचारार्धगन्धाक्षपुष्पैः सम्पूज्य उत्थाय शुचिमध्ये चतुर्वारम् ओम हरिः ओम समुद्रादुर्मेर्मधुमापुदारदुर्वेशीरघे सप्तहस्तासो अस्यारिकादो वेकबोरो रविमहो देवो मर्याम् आविवेशविदाहेतं वाणिर्मुच्यमानङ्गविदेवासो घृतमन्वविन्दन्नान्द्र एकगो सूर्य एकं जगानवेनादे एता अर्घं
देहत्यात् समुद्रात् सतप्रजाहि गुणानावचक्षे वेदस्य धारा अभिजागशे मिहिरण्ययो वेदसो मध्य आसां संवत्सरबन्धि सरितो नदेन अन्तर्हृता मनसा भूयमानाः एते अरेगन्धोर्मायो वेदस्य मृगा इव क्षिपणोरीकमाणा सिन्धोरिव प्रद्वधयन्ति जपाः वेदस्य धारा अरुभोनकाशी काष्ठा भिन्दन्नुर्मिभिः पिन्वमानः प्रबन्धसमने भजोखाः कल्याण्यः स्मयमानासो अग्निम्मा वेदस्य धारा समिधो न तन्तताजुकाणो हर्यतियावेदाः कन्या इव भालूयते यत्र यतो वेदस्य धारा अभितत्पवन्ते हरगतसुष्टुदेङ्गभ्यमा जीवसमा सुभद्रा द्रवीणानि दत्तानि मन्दगन्नयदेवतारो वेदस्य धारा मधुमत्पवन्ते मन्दे पिषमं भुवनमधिश्रितमन्तः समुद्रे रत्यन्तरायुखी मधुमन्दन्द ऊर्मिमूर्धनं दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं मार्गो सम्राजमदिञ्जनानामासन्नाभद्रं जनयन्त देवाः स्वविद्यारुद्रावसवो ॐ प्रातराहुदेवाहुदेवाय वरदामय रसोऽस्या अनिलसिकाये कुम्भ्यो दत्तो वहन्ति पूर्णा दत्तिवरापतसुपूर्णा पुनरापतावसने मार्गेणावः एकामोर्जघोषादक्रतो स्वाहा इदमग्ने वैश्वानराय वसुरुद्रारुरडिभ्यः सप्तपदेवगे द्वश्च नामा प्रोक्षज्ञान्त्यागः वसुन्दारां जुहियात ओम तत्पदे अग्ने समिधः सप्तजिह्वाः सप्तप्रेषजः सप्तधाम प्रियाणि सप्तहोत्राः सप्तधात्वा जयन्ति सप्तयोनिराप्रणमते कृते स्वाहा ज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च शुक्रस्वरेण पाश्चात्यघोः ईद्रं च अन्याद्रं च सत्रं च प्रतिसत्रं च वेतश्च संवेतश्च सपराः वेतश्च सत्यश्च ध्रुवश्च धरुणश्च यजित्यसेनजित्य सुखेनश्च अन्धुमित्रश्च दूरे अमित्रश्च गणः ईद्रक्ष स एतादृक्ष स गुणः सदृक्ष सह प्रतिसदृक्ष स एतनामिदाश्च संविदादो नो अद्यतभरतो मरुतो जग्ने अस्मिन्नानुतिश्चानुवर्त्मानो भवन्तो इमकुस्तनमूर्च ससन्दन्दयातां ब्रवीणमग्ने शरीरस्य मध्ये उत्सञ्जुमृगमधुमन्दं वर्ग समुद्रीय सदनमाविवस्व घृतं मिमिक्ष घृतमस्य लो निर्घृत श्रितो घृतमस्य धामानुभवधमादयस्व स्वाहा घृतं ब्रेकभवक्षि हव्यं वसोः पवित्रमसि शतधारं वसोः पवित्रमसि सहस्रधारं स्वा सविता पुरादु वसोः पवित्रनात्रत्यागः ऐशान्यां विभूतिं गृहीत्वा राधारमण भगवान की जय कल्याणेश्वर महादेव की जय पितृनारायण भगवान की जय सत्य सनातन धर्म की जय ओम नमः पार्वती पतये हर हर महादेव। चलो भले आया पितृ आयो भले आया बालू काई आ जा चूड़ा जो पड़े एड़ो कम क्या हेलो पगे लगवेला दादा आई जाओ मेरी राशि बच जाओ पगे दादा आई आऊं लगो दादा मेरे सारो થઈ જાય મને રાજી ગઈ नारियल ना रख्या दादा ये काम केड़ो नारियल ना रख्या दादे थे हां बोल થઈ ભાઈ એનું બોલાઈ ભાઈ હાણે રખી દીંદા હા આંચા બાલુ નહીં ના માફ કરજા હા
હલો છોકરા પગે લગી નો દાદા અહીંયા मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलाय तनो हरि सर्वमंगल मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते नारायणी नमोस्तुते पेरवा हस्तैः देवादिवंदनम् हाथ जोड़े भगवान ने अपने आरती आदित्य नारायण ध्यान नमो नमः चरण कमले मंत्र पुष्पांजलि समर्पयामि हमारे आगे भगवान स्वरूप से यहाँ बता दिया आपको बैठा था फूल बता दिया आपको मंत्र पुष्पांजलि समर्पयामि बेहाथ जोड़ी नमस्कार छोड़ जय रण छोड़ माखन चोर मोर मुकुट पीतांबर धारी जय रण छोड़ माखन चोर वंदन तमने वारंवारी जय रण छोड़ माखन चोर हे जय रण छोड़ माखन चोर
જોયા રે ભાજીમાં હરજી જોયા રે દૂધીમાં દીવા બળે બટેટામાં બંસીધાર રીંગણમાં રણ છો કોબીમાં કાનજી જોયા રે કોબીમાં કાનજી જોયા રે દૂધીમાં દીવા બળે એ હરદમ ધૂન મચાવો મારા વાલા કાનુડાની ધૂન મચાવો ધીરે પ્રભુને પોકારીએ શ્યામને સંભાળીએ લઈએ જીવતરનો લાવો ધીરે છોડો જંજાળને સમરો ગોપાળને છોડો જંજાળને સમરો ગોપાળને ગોવિંદના ગુણલા ગાવો રે એ હરદમ ધૂન મચાવો મારા વાલા કાનુડાની ધૂન મચાવો ધીરે અહીંયાના હેતથી ભક્તિને ભાવથી અહીંયાના હેતથી ભક્તિને ભાવથી રાધાવર શ્યામને રીઝાવો ધીરે એ હરદમ ધૂન મચાવો મારા વાલા કાનુડાની ધૂન મચાવો ધીરે રાધે શ્યામ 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 બોલો ને સૌને બોલાવો ધીરે એ હરદમ ધૂન મચાવો મારા વાલા કાનુડાની ધૂન મચાવો ધીરે પંખીડાને કરવી